श्री महालक्ष्मी श्रीमहालक्ष्मी अष्टकं नारायणी स्तुति ॐ नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते हस्ते महालक्ष्मी नमोस्तुते महालक्ष्मी नमोस्तु ते नमस्ते गरुडारूढे डोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु ते महालक्ष्मी नमोस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करे सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते महालक्ष्मी नमोऽस्तु ते सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्ति प्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तु ते महालक्ष्मी नमोस्तुते ते आद्यन्तरहिते देवी आदिशक्तिमहेश्वरी योगग्ने योगसम्भूते महालक्ष्मी नमोस्तुते, ते महालक्ष्मी नमोऽस्तु ते स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवी महालक्ष्मी नमोस्तु ते महालक्ष्मी नमोस्तु ते पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशि जगन्मातः महालक्ष्मी नमोस्तु ते महालक्ष्मी नमोस्तुते, ते स्वेताम्बरधरे देवी नानालङ्कारभूषिते जगस्थिते जगन्मातः महालक्ष्मी नमोस्तुते. ते महालक्ष्मी नमोस्तुते. ते महालक्ष्म्यष्टकं स्तोत्रं यः पठेद्भक्तिमान्नरः स सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा नारायणी स्तुति सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गदे देवी नारायणी नमोऽस्तु ते नारायणी नमोस्तु ते कलाकाष्ठादिरूपेण परिणाम प्रदायिनी विश्वस्य परतो शक्ते नारायणी नमोऽस्तु ते नारायणी नमोस्तु ते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्धसाधके शरण्ये त्र्यम्बके देवी नारायणी नमोस्तु ते नारायणी नमोस्तु ते सृष्टिस्थितिविनाशानां शक्तिभूते सनातनी गुणाश्रये गुणमयी नारायणि नमोऽस्तु ते नारायणे ते शरणागतदीनार्त परित्राणपरायणे सर्वस्यार्ति हरे देवी नारायणि नमोऽस्तु ते नारायणि नमोऽस्तु ते धरे महावृषभवाहिनी माहेश्वरीस्वरूपेण नारायणि नमोस्तुते ते नमोस्तुते नमोस्तु ते शङ्खचक्रगदाशार्ङ्गगृहीतपरमायुधे प्रसीदवैष्णवीरूपे नारायणे नमोस्तु ते नारायणि नमोऽस्तु ते लक्ष्मीलज्जे महाविद्ये श्रद्धे पुष्टिस्वधे ध्रुवे महारात्रिमहामाये नारायणि नमोऽस्तु ते नारायणि नमोस्तु ते दंष्ट्राकराळवदने शिरोमाला विभूषिते चामुण्डे मुण्डमधने नारायणि नमोऽस्तु ते नारायणि नमोऽस्तु ते सर्वस्वरूपे सर्वे सर्वशक्तिसमन्विते भयेभ्यस्त्राहिनो देवी दुर्गे देवि नमोस्तु ते दुर्गे देवि नमोस्तु ते ॐ श्रीमात्रे नमः ॐ श्रीमात्रे नमः ॐ श्रीमात्रे नमः हरिः ओम् अन्दरकी చిన్మయా మిషన్ భీమవరం ఛానల్లో చిన్న పిల్లలకు సంబంధించిన భగవద్గీత శ్లోకాసు స్తోత్రాలు భజనలు అలాగే పెద్దవాళ్ళకు సంబంధించిన ఉపన్యాసాలు మహిళలకు సంబంధించిన పారాయణలు పూజలు కావచ్చు అన్ని విధాలైనటువంటి అంశముల్ని ఇందులో అప్లోడ్ చేయడం జరుగుతుంది కాబట్టి ఎక్కువ మంది ఉపయోగించుకొని తద్వారా జ్ఞానమును పొంది ఆనందకరమైన శాంతియుతమైన జీవనమును అలవాటు చేసుకోవాలన్నదే మా యొక్క విన్నపం కావున ప్రతి ఒక్కరికి మీకు తెలిసిన వాళ్ళందరికీ కూడా షేర్ చేయండి ధన్యవాదములు హరి ఓం